दशमस्कन्धः अथ पञ्चविंशोऽध्यायः 25th chapter रागं नाटै श्रीशुकोवाच इन्द्रस्तदात्मनः पूजा विज्ञाय विगता नृप गोपेभ्यः कृष्णनाथेभ्यः नन्दादिभ्यश्चुकोपसः गणं सामर्थ्यं नाम मेघानां च अन्तकारिणाम् इन्द्रः प्राचोदयत् क्रुद्धः वाक्यं च आहेशमान्युत अहो श्रीमदमाहात्म्यं गोपानां काननौकसाम् कृष्णं मर्त्यमुपाश्रित्य ये चक्रुः देवहेलनं यदा दृढैकर्ममयैः क्रतुभिः नामनो विद्याम् आन्वीक्षिकीं हित्वा तितीर्षन्ति भवार्णवम् वाचालं बालिशं स्तब्धं मह्यं पण्डितमानिनं कृष्णं मर्त्यमुपाश्रित्य गोपा मे चक्रुरप्रियं तेषां श्रियावलिप्तानां कृष्णेन आध्मायितात्मनां दुनुत श्रीमदस्तम्भं पशून्नयत संशयम् अहं च ऐरावतं नागम् आरुह्यानुव्रजे व्रजम् मरुद्गणैः महावीर्यैः नन्दगोष्ठजिगांसया श्रीशुकोवाच इत्थं भगवता ज्ञप्ता मेघा निर्मुक्तबन्धनागा नन्दगोकुलमासारैः पीडयामासु रोजसा विद्योत्तमाना विद्युद्भिः स्तनन्तः स्तनयित्नुभिः तीव्रैः मरुद्गणैर्नुन्नाववृषुः जलशर्कराः स्थूला स्थूला वर्षधारा मुञ्जस्वभ्रेक्ष्वभीक्ष्णशः जलौकैः प्लाव्यमाना भूगूना दृश्यत नतोन्नतम् अत्यासार अतिवातेन पशवो जातवेपनाः गोपा गोप्यश्च शीतार्ताः गोविन्दं शरणं ययुः शिरःसुतांश्च कायेन पृच्छाद्य आसारपीडिताः वेपमाना भगवतः पादमूलमुपाययुः कृष्ण कृष्ण महाभाग त्वन्नातं गोकुलं प्रभो त्रातुम् अर्हसि देवानः कुपितात् भक्तवत्सला शिलावर्षनिपातेन अन्यमानवचेतनम् निरीक्ष्य भगवान् मेने कुपित इन्द्रकृतं हरिः अपर्प्यत्तुल्बनं वर्षम् अतिवातं शिलामयं स्वयागे विगते स्माभिः इन्द्रो नाशाय वर्षति तत्र प्रतिविधिं सम्यग् आत्मयोगेन साधय लोकेशमानिना मौर्यात् हरिष्ये श्रीमदं तमः न हि सद्भावयुक्तानां सुराणाम् ईशविस्मयः मत्तो असता मानभङ्गः प्रशमाय उपकल्पते तस्मात् मच्छरणं गोष्ठं मन्नाथं मत्परिग्रहम् गोपाये स्वात्मयोगेन सोऽयं मे व्रत आहितः तस्मात् मच्छरणं गोष्ठं त्वन्मन्नाथं मत्परिग्रहम् गोपाये स्वात्मयोगेन सोऽयं मे व्रत आहितः इत्युक्त्वा एकेन हस्तेन कृत्वा गोवर्धनाचलम् दधारलीलया कृष्णः चक्राकमिव बालकः अदाग भगवान् गोपान् हे अम्बा दात्रा वृजोकसः यतोपजोषं विशद गिरिगर्तं सगोधना तत्रासह्यवत्कार्यः मदहस्तात् अद्रिनिपातने वातवर्षभयेन अलं तत्रानं विहितं किवः तदा निर्विविशुर्गर्तं कृष्णाश्वासितमानसा यथावकाशं सदनाः सद्व्रजास उपजीविनः क्षुदव्यतां सुखापेक्षां हित्वा तैः व्रजवासिभिः वीक्ष्यमानो ददौ वद्रिं सप्ताहं नाचलत्पदात् कृष्णयोगानुभावं तं विशाम्य इन्द्रोऽतिविस्मितः निस्तम्भो भ्रष्टसङ्कल्पः स्वान्मेघान् सन्न्यवारयत् कम्यब्रह्मुदितादित्यं वातवर्षं च दारुणं निशाम्य उपरतं गोपान् गोवर्धनदुरोब्रवीत् निर्यातत्यज तत्रासं गोपाः स्त्रीधनार्भकाः
उपारतं आदवर्षं युतप्रायास्त निम्नगाः ततस्ते निर्ययुर्गोपाः स्वं स्वम् आदाय गोधनं शकटोढोपकरणं श्रीबालस्तविहा विराशनैः भगवानपि तं शैलं स्वस्थाने पूर्ववत् प्रभुः पश्यतां सर्वभूतानां स्थापयामास लीलया तं प्रेम वेगानिवृताव्रजौकसो यथा समीयुः परिरम्भणादिदिभिः गोप्यश्च सस्नेहमपूजयन् मुदा ददि अक्षताद्भिः युजः सदाशिषः यशोदारोहिणी नन्दः रामश्च बलिनावरः कृष्णमालिङ्ग्य युयुजुः आशिषः स्नेहकातराः दिवि देवगणा साध्याः सिद्धगन्धर्वचारणाः तुष्टुः मुचुस्तुष्टाः पुष्पवर्षाणि पार्थिव शङ्खदुन्दुभयोनिदुः दिवि देव प्रणोदिताः जगुर्गन्धर्वपतयः तुम्बुरु प्रमुखा नृप अतोऽनुरक्तैः पशुपैः परश्रितः राजन् स गोष्ठं सबलो व्रजद्धरिः तथा विधान्यस्य कृतानि गोपिका गायत्र्योर्मुदिता हृदिस्पृशः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे पञ्चविंशोऽध्यायः। श्रीहरये नमः, श्रीहरये नमः, श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द।